श्री सीतारामचंद्राभ्यां नमः। श्रीमद्वाल्मीकी रामायणं बालकांडं चतुश्चत्वारिंशः सर्गः। स गत्वा सागरं राजा गङ्गयानुगतस्तदा प्रविवेश तलं भूमेः यत्र ते भस्मसात्कृताः। भस्मन्यथा प्लुते राम गङ्गायाः सलिलेन वै। सर्वलोकप्रभुर्ब्रह्मा राजानम् इदमब्रवीत्। तारिता नरशार्दूल दिवं याताश्च देववत्। षष्टिः पुत्रसहस्राणि सागरस्य महात्मनः। सागरस्य जलं लोके यावत् स्थास्यति पार्थिव। सागरस्यात्मजाः सर्वे दिवि स्थास्यन्ति देववत्। इयं च दुहिता ज्येष्ठा तव गंगा भविष्यति। त्वत्कृतेन च नाम्नाथ लोके स्थास्यति विश्रुता। गंगा त्रिपथगा नाम दिव्या भागीरथीति च। त्रीन् पथो भावयन्तीति तस्मात् त्रिपथगा स्मृता। पितामहानां सर्वेषां त्वमत्र मनुजाधिप। कुरुष्व सलिलं राजन् प्रतिज्ञामपवर्जय। पूर्वकेण हिते राजन्स्तेनाति यशसा तदा। धर्मिणां प्रवरेणाथ नैष प्राप्तो मनोरथः। तथैवांशुमता वत्स लोके प्रतिमतेजसा। गंगां प्रार्थयता नेतुं प्रतिज्ञानापवर्जिता। राजर्षिणा गुणवता महर्षि समतेजसा। मत्तुल्य तपसा चैव क्षत्रधर्मस्थितेन च। दिलीपेन महाभाग तव पित्राति तेजसा। पुनर्न शकिता नेतुं गंगां प्रार्थयता नघ। सा त्वया समतिक्रान्ता प्रतिज्ञा पुरुषर्षभ। प्राप्तोऽसि परमं लोके यशः परमसम्मतम्। तच्च गंगावतरणं त्वया कृतमरिन्दमा। अनेन च भवान् प्राप्तो धर्मस्यायतनं महत्। प्लावयस्व त्वमात्मानं नरोत्तम सदोचिते। सलिले पुरुष श्रेष्ठ शुचिः पुण्यफलो भव। पितामहानां सर्वेषां कुरुष्व सलिलक्रियां। स्वस्ति तेस्तु गमिष्यामि स्वं लोकं गम्यतां नृप। इत्येवमुक्त्वा देवेशः सर्वलोकपितामहः। यथा गतं तथा गच्छत् देवलोकं महायशाः। भगीरथस्तु राजर्षिः कृत्वा सलिलमुत्तमम्। यथा क्रमं यथा न्यायं सागराणां महायशाः। कृतोदकः शुचिराजा स्वपुरं प्रविवेशः। समृद्धार्थो नरश्रेष्ठ स्वराज्यं प्रशशासः। प्रमुमोद च लोकस्तं नृपमासाद्य राघव।
नष्टशोकः समृद्धार्थो बभूव विगतज्वरः एष ते रामगङ्गाया विस्तरोभिहितो मया स्वस्ति प्राप्नुहि भद्रं ते सन्ध्याकालोऽति वर्तते धन्यं यशस्यमायुष्यं पुत्यं स्वर्ग्यमथापि च यः श्रावयति विप्रेषु क्षत्रियेष्वितरेषु च प्रीयन्ते पितरस्तस्य प्रीयन्ते दैवतानि च इदमाख्यानमायुष्यं गङ्गावतरणं शुभं यः शृणोति च काकुत्स्थ सर्वान् कामानवाप्नुयात् सर्वे पापाः प्रणश्यन्ति आयुः कीर्तिश्च वर्धते। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे चतुश्चत्वारिंशः सर्गः।